ओं श्री मात्रे नमः। श्री दुर्गास्तोत्रम्। वैशम्पायन उवाच। विराटनगरं रम्यं गच्छमानो युधिष्ठिरः अस्तुवन्मनसा देवीं दुर्गां त्रिभुवनेश्वरीं यशोदागर्भसम्भूतां नारायणवरप्रियां नन्दगोपकुले जातां मङ्गल्यां कुलवर्धनीं कंसविद्रावणकरीं असुराणां क्षयं करीं शिलातटविनिक्षिप्ताम् आकाशां प्रतिगामिनीं वासुदेवस्य भगिनीं दिव्यमाल्यविभूषितां दिव्याम्बरधरां देवीं खड्गकेटकधारिणीं भारावतरणे पुण्ये ये स्मरन्ति सदाशिवां तान् वै तारयसे पापात् पङ्के गामिव दुर्बलां स्तोतुं प्रचक्रमे भूयो विविधैः स्तोत्रसम्भवैः आमन्त्र्य दर्शनाकाङ्क्षी राजा देवीं सहानुजः। नमोऽस्तु वरदे कृष्णे कुमारी ब्रह्मचारिणि बालार्कसदृशाकारे पूर्णचन्द्रनिभानने चतुर्भुजे चतुर्वक्त्रे पीनश्रोणिपयोधरे मयूरपिच्छवलये केयूराङ्गदधारिणि भासि देवि यथा पद्मा नारायणपरिग्रहः स्वरूपं ब्रह्मचर्यं च विशदं तव केचरी कृष्णच्छ विषमा कृष्णा सङ्कर्षणसमानना बिभ्रति विपुलो बाहु शक्रध्वजसमुच्छ्रयौ पात्री च पङ्कजी घण्टी स्त्रीविशुद्धा च या भुवि पाशं धनुर्महाचक्रं विविधान्यायुधानि च कुण्डलाभ्यां सम्पूर्णाभ्यां कर्णाभ्यां च विभूषिता चन्द्रविस्पर्धिना देवी मुखेन त्वं विराजसे मुकुटेन विचित्रेण केशबन्धेन शोभिना भुजङ्गाभोगवासेन श्रोणिसूत्रेण राजता विभ्राजसे चाबद्धेन भोगेनेवेहमन्दरः ध्वजेन शिखिपिच्छानामुच्छ्रित्तेन विराजसे कौमारं व्रतमास्थाय त्रिविधं पावितं त्वया तेन त्वं स्तूयसे देवी त्रिदशैः पूज्यसे अपि च त्रैलोक्यरक्षणार्थाय महिषासुरनाशिनि प्रसन्ना मे सुरश्रेष्ठे दयां कुरु शिवा भव जया त्वं विजयी चैव सङ्ग्रामे च जयप्रदा ममापि विजयं देहि वरदा त्वं च साम्प्रतं विन्ध्ये चैव नगश्रेष्ठे तव स्थानं हि शाश्वतं काळि काळि महाकाळि शीधुमांसपशुप्रिये कृतानुयात्रा भूतैस्त्वं वरदा कामचारिणि भारावतारे ये च त्वां संस्मरिष्यन्ति मानवाः प्रणमन्ति च ये त्वां हि प्रभाते तु नरा भुवि न तेषां दुर्लभं किञ्चित् पुत्रतो धनतो अपि वा दुर्गा तारयसे दुर्गे तत्त्वं दुर्गा स्मृता जनैः कान्तारेष्ववसन्नानां मग्नानां च महार्णवे दस्युभिर्वा निरुद्धानां त्वं गतिः परमानृणां जलप्रतरणे चैव कान्तारेष्वटवीषु च ये स्मरन्ति महादेवी न च सीदन्ति ते नराः त्वं कीर्तिः श्रीधृतिः सिद्धिर्वीर्विद्या सन्ततिर्मतिः सन्ध्यारात्रिः प्रभानिद्रा ज्योत्स्ना कान्तिः क्षमा दया नृणां च बन्धनं मोहं पुत्रनाशनं धनक्षयं व्याधिं मृत्युं भयं चैव पूजिता नाशयष्यसि सोऽहं राज्यात् परिभ्रष्टः शरणं त्वां प्रसन्नवान् प्रणतश्च यथा मूर्ध्ना तव देवी सुरेश्वरी त्राहि मां पद्मपत्राक्षी सत्ये सत्या भवस्य नः शरणं भव मे दुर्गे शरण्ये भक्तवत्सले एवं स्तुता हि सा देवी दर्शयामास पाण्डवम् उपगम्य तु राजानामिदं वचनमब्रवीत् देव्युवाच शृणु राजन् महाबाहो मदीयं वचनं प्रभो भविष्यत्यचिरा देवी सङ्ग्रामे विजयस्तव मम प्रसादान्निर्जित्य हत्वा कौरववाहिनीं राज्यं निष्कण्टकं कृत्वा भोक्ष्यसे मेदिनीं पुनः भातृर्भिः सहितो राजन् प्रीतिं प्राप्स्यसि पुष्कलां मत्प्रसादाच्छते सौख्यम् आरोग्यं च भविष्यति ये च संकीर्तयिष्यन्ति लोके विगतकल्मषाः तेषां तुष्टा प्रदास्यामि राज्यमायुर्वपुः सुतं प्रवासे नगरे चापि सङ्ग्रामे शत्रुसङ्कटे अटव्यां दुर्गकान्तारे सागरे गहने गिरौ ये स्मरिष्यन्ति मां राजन् यदाहं भवता स्मृता न तेषां दुर्लभं किञ्चित् अस्मिन् लोके भविष्यति इदं स्तोत्रवरं भक्त्या शृणुयाद्वा पठेत वा तस्य सर्वाणि कार्याणि सिद्धिं यास्यन्ति पाण्डवाः मत्प्रसादाच्छवः सर्वान् विराटनगरे स्थितान् न प्रज्ञास्यन्ति कुरवो नरा वा तन्निवासिनः इत्युक्त्वा वरदा देवी युधिष्ठिरमरिन्दमं रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरधीयत इति श्रीमन्महाभारते विराटपर्वणि देवी स्तोत्रम्। ओं श्रीमात्रे नमः।